प्राणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रीगुरुभ्यो नमः। हरिः ओम्। द्वे इति द्वे वामदेवसत्रे देवसत्रे द्वादशाः देवसत्रे इति देवसत्रे द्वादशाश्च द्वादशाः इति द्वादशाः चैव एव त्रयस्त्रिविंशदः त्रयस्त्रिविंशदश्च त्रयस्त्रिविंशदः इति त्रयस्त्रिविंशत् च य एवं विद्वागुंसः विद्वागुंसस्त्रयस्त्रिविंशदः त्रयस्त्रिविंशदः मासते त्रयस्त्रिविंशदहमिति त्रयस्त्रिविंशत् आसते साक्षादेव साक्षादिति साक्षात् एव देवताः अभ्यारोहन्ति यथा अभ्यारोहन्तीत्यभि आरोहन्ति यथा खलु वै श्रेयानभ्यारूढः कामयते अभ्यारूढ इत्यभि आरूढः कामयते तथा करोति यद्यपविध्यति पापीयान् अपविध्यतीत्यपविध्यति पापीयान् भवति यदि नावविध्यति अपविध्यति सदृङ् अपविध्यतीत्यपविध्यति सदृङ्गिति सदृङ् एवं विद्वागुंसः विद्वागुंसस्त्रयस्त्रिविंशदः त्रयस्त्रिविंशदः मासते त्रयस्त्रिविंशदहमिति त्रयस्त्रिविंशत् आसते विपाप्मनाः भ्रातृव्येण वर्तन्ते हर्भाजः अहर्भाजो वै अहर्भाज इत्यहः भाजः वा एता देवाः अग्रे आहरन्नहः अहरेकः एको भजत अभजताहः अहरेकः एकस्ताभिः ताभिर्वै ते प्रबाहुगार्ध्रुवन् प्रबाहुगिति प्रबाहुग आर्ध्रुवन् एवं विद्वागुंसः विद्वागुंसस्त्रयस्त्रिविंशदः त्रयस्त्रिविंशदः मासते त्रयस्त्रिविंशदहमिति त्रयस्त्रिविंशत् आसते सर्व एव प्रबाहुगध्रुवन्ति प्रबाहुगिति प्रबाहुग ध्रुवन्ति सर्वे
सर्वे ग्रामणीयम् ग्रामणीयमिति ग्रामणीयम् प्राप्नुवन्ति आप्नुवन्ति पञ्चाः भवन्ति पञ्चाः इति पञ्चाः भवन्ति पञ्च वै ऋतवः संवत्सर ऋतुषु संवत्सर इति संवत्सरः ऋतुष्वेव संवत्सरे प्रति संवत्सर इति संवत्सरे प्रतिष्ठन्ति अथो पञ्चाक्षरा अथो इत्यथो पञ्चाक्षरा पङ्क्तिः पञ्चाक्षरेति पञ्च अक्षरा पङ्क्तिः पाङ्गः पाङ्गो यज्ञः यज्ञो यज्ञमेव अवरुन्धते त्रीण्याश्विनानि भवन्ति त्रय इमे लोका येष्वेव लोकेषु प्रतिष्ठन्ति अथो त्रीणि अथो इत्यथो त्रीणि वै यज्ञस्येन्द्रियाणि तान्येव अवरुन्धते विश्वजित् भवति विश्वजिदिति विश्वजित् अन्नाद्यस्यावरुध्यै अन्नाद्यस्येत्यन्नाद्यस्य अवरुध्यै सर्वपृष्ठः अवरुद्ध्या इत्यवरुध्यै सर्वपृष्ठो भवति सर्वपृष्ठ इति सर्वपृष्ठः भवति सर्वस्याभिजित्यै वाक् अभिजित्या इत्यभिजित्यै वाग् वै द्वादशाहो यत् द्वादशाः इति द्वादशाः द्वादशाहमुपेयुः द्वादशाहमिति द्वादशाहम् उपेयुरनाप्ताम् उपेयुरित्युपयुः अनाप्ताम् उपेयुः उपदासुकैषाम् उपदासुकेद्युपदासुका येषाम् वाक् स्यादुपरिष्टाद् द्वादशाहमिति द्वादशाहम् उपयन्ति आप्तामेव वाचमुपयन्ति यन्ति तस्मादुपरिष्टाद् वाचा वदामो अवान्तरम् वै अन्तरम् वै दशरात्रेण
प्रजापतिः दशरात्रेणेति दशरात्रेण प्रजापतिः प्रजाः प्रजापतिरिति प्रजापतिः प्रजा असृजत प्रजा इति प्रजाः असृजत यद्दशरात्रः दशरात्रो भवति दशरात्र इति दशरात्रः भवति प्रजाः प्रजा एव प्रजा इति प्रजाः एव तद्यजमानाः यजमानाः सृजन्ते सृजन्त एतागुम्ह हवै वा उदङ्गः उदङ्गः शौल्वायनः शौल्वायनः सत्रस्य वृद्धिमुवाच उवाच यद्दशरात्रः दशरात्रो यत् दशरात्र इति दशरात्रः यद्दशरात्रः दशरात्रो भवति दशरात्र इति दशरात्रः भवति सत्रस्य अथो इत्यथो यदेव पूर्वेष्वहस्सु अहस्सु विलोम अहस्विद्यहसु विलोम क्रियते विलोमेति विलोम क्रियते तस्यैव एवैषा एषा शान्तिः शान्तिर्व्यनीकाः व्यनीका वै व्यनीका इति द्वि अनीकाः वा एता रात्रयः रात्रयो यजमानाः यजमाना विश्वजित् सह विश्वजिदिति विश्वजित् सहातिरात्रेण अतिरात्रेण पूर्वाः अतिरात्रेणेत्यतिरात्रेण पूर्वा षोडश सहातिरात्रेण अतिरात्रेणोत्तराः अतिरात्रेणेत्यतिरात्रेण उत्तरा षोडश उत्तरा इत्युत्तराः षोडश एवं विद्वागुंसः त्रयस्त्रिगंशतः मासते त्रयस्त्रिगंशतमिति त्रयस्त्रिगंशत् अहम् आसत येषाम् व्यनीका प्रजा व्यनीकेति द्वि अनीका प्रजा जायते प्रजेति प्रजा जायतेति रात्रौ अतिरात्रावभितः अतिरात्रावित्यतिरात्रौ अभितो भवतः परिगृहेद्ये परिगृहेद्या इति परिगृहेत्यै अविद्या अकामयन्त सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमियामेति इति ते सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् न प्राजानन् अजानन् न सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमायन् आयन्ते तयेवम् एकगुंशत्रिगंशत्रात्रम्
क्षत्रिकम् शद्रात्रमपश्यन् क्षत्रिकम् शद्रात्रमिति क्षत्रिकम् शतरात्रम् अपश्यन्तम् तमा आहरन् अहरन्तेन तेनायजन्त अयजन्त ततः ततो वै ते सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकम् प्राजानन् अजानन् सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमायन् आयनये एवम् विद्वागुंसः क्षत्रिकम् शद्रात्रम् क्षत्रिकम् शद्रात्रमासते क्षत्रिकम् शद्रात्रमिति क्षत्रिकम् शतरात्रम् आसते सुवर्गम् सुवर्गमेव सुवर्गमिति सुवहागम् एव लोकम् प्रजानन्ति सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकयन्ति ज्योतिरतिरात्रः अतिरात्रो भवति अतिरात्र यद्यति रात्रः भवति ज्योतिरेव पुरस्ताद् दधते सुवर्गस्य लोकस्य सुवर्गस्येति सुवहागस्य लोकस्यानुख्याति षडः अनुख्यात्या यद्यनोख्याति षडः भवन्ति षडः इति षडः भवन्ति षड्वै ऋतवः ऋतुष्वेव एव प्रतिष्ठन्ति चत्वारो भवन्ति चतस्रो दिशो दिक्ष्वेव एव प्रतिष्ठन्ति असत्रम् वै वा एतद्यत् यदछन्दोमम् अछन्दोमय्यत् अछन्दोममित्यछन्दः यच्छन्दोमाः छन्दोमा भवन्ति छन्दोमा इति छन्दः माः भवन्ति तेन सत्रम् देवताः देवता एव पृष्ठैरव रन्धते पशून् छन्दोमैरोजः छन्दोमैरिति छन्दः ओजो वै वीर्यम् पृष्ठानि पशवश्छन्दोमाः छन्दोमा ओजसि छन्दोमा इति छन्दः माः ओजस्येव वीर्ये पशुष प्रतिष्ठन्ति क्षत्रिकम् शद्रात्रः क्षत्रिकम् शद्रात्रो भवति क्षत्रिकम् शद्रात्र इति क्षत्रिकम् शतरात्रः भवति क्षत्रिकम् शदक्षरा बृहति क्षत्रिकम् शदक्षरेति क्षत्रिकम् शत अक्षरा बृहति दार्हताः पशवो बृहत्यैव एव पशूनव रुन्धते बृहति छन्दसाम् स्वाराज्यमाश्नुत स्वाराज्यमिति स्वराज्यम् अश्नुवते स्वाराज्यम् स्वाराज्यमिति
स्वयमिति स्वराज्यम् य एवम् विद्वागंसः क्षत्रिगं शद्रात्रमासते क्षत्रिगं शद्रात्रमिति क्षत्रिगं शतरात्रम् आसते सुवर्गमिति सुवहार्गम् एव लोकम् अतिरात्रावभितः अतिरात्राविद्यति रात्रो अभितो भवतः सुवर्गस्य लोकस्य सुवर्गस्येति सुवहार्गस्य लोकस्य परिगृहेत्या इति परिगृहेत्यै वसिष्ठो हतपुत्रो कामयत हतपुत्र इति हतपुत्रः अकामयत विन्देय प्रजामिति प्रजाम् अभिसौदासान् भवेयमिति सः स एकस्मान्नपञ्चाशमपश्यत् एकस्मान्नपञ्चाशमित्येकस्मात् न पञ्चाशम् अपश्यत्तम् तमा तेनायजत ततो वै सः सोविन्दत अविन्दत प्रजामिति प्रजाम् अभिसौदासान् अभवद्ये एवम् विद्वागंसः एकस्मान्नपञ्चाशमासते एकस्मान्नपञ्चाशमित्येकस्मात् आसते विन्दन्ते प्रजामिति प्रजाम् भ्रातृव्यान् भवन्ति त्रयस्त्रिवृतः त्रिवृतोऽग्निष्टोमाः त्रिवृत इति त्रिवृतः अग्निष्टोमा भवन्ति अग्निष्टोमा इत्यग्निस्तोमाः भवन्ति वज्रस्यैव एव मुखगंसम् सर्गष्यन्ति दश पञ्चदशा भवन्ति पञ्चदशा इति पञ्चदशाः भवन्ति पञ्चदशो वज्रः पञ्चदश इति पञ्चदशः वज्रो वज्रमेव भ्रातृव्येभ्यः हरन्ति षोडशिमदिति षोडशिमद् दशममहः भवति वज्रे एव वीर्यम् दधति सप्तदशा भवन्ति सप्तदशा इति सप्तदशाः अन्नाद्यस्येद्यन्नाद्यस्य अवरुद्ध्या अवरुद्ध्या इत्यवरुध्यै अथो यद्यथो प्रैव एव तैर्जायन्ते पृष्ठ्यः षडहो भवति षडः इति षड् अहः भवति षड् वै
वा ऋतवः ऋतवः षट्पृष्ठानि पृष्ठैः पृष्ठैरेव येवर्तोन् ऋतानन्वारोहन्ति ऋतभिः अन्वारोहन्तीत्यनो आरोहन्ति ऋतभिः संवत्सरम् ऋतभिरित्यऋतोभिः संवत्सरम् ते संवत्सरमिति संवत्सरम् ते संवत्सरे संवत्सर एव संवत्सर इति संवत्सरे एव प्रतितिष्ठन्ति द्वादशैकविगंशाः एकविगंशा भवन्ति एकविगंशाः भवन्ति प्रतिष्ठित्या अथो प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो रुचम् अथो इत्यथो रुचमेव आत्मन् दधते बहवः षोडशिनः भवन्ति विजित्यै षट् विजित्या इति विजित्यै षडाश्विनानि भवन्ति षड्वै वा ऋतवः ऋतश्वेव एव प्रतितिष्ठन्ति ऊणातिरिक्ता वै ऊणातिरिक्ता इत्यूना अतिरिक्ताः वा एता रात्रय यदेकस्यै न पंचाशदतिरिक्ताः अतिरिक्ता यद्यतिरिक्ताः तद्यत् यद्भूयसीरष्टाचत्वारिगंशतः ऊणात् अष्टाचत्वारिगंशत यद्यष्टाचत्वारिगंशतः ऊणाच्च खलु वै वा अतिरिक्तादित्यतिरिक्तात् च प्रजापतिरिति प्रजापतिः प्राजायत अजायत ये प्रजाकामाः पशुकामाः प्रजाकामा इति प्रजाकामाः पशुकामाः स्युः पशुकामा इति पशुकामाः स्युस्ते एता आसीरन् प्रैव एव जायन्ते प्रजया पशुभिः प्रजयेति प्रजया पशुभिर्वैराजः पशुभिरिति पशुभिः वैराजो वै वा एषः एष यज्ञः यज्ञो यदेकस्मान्न पञ्चाशः एकस्मान्न पञ्चाशो ये एकस्मान्न पञ्चाश इत्येकस्मात् न पञ्चाशः य एवं विद्वागुंसः एकस्मान्न पञ्चाशम् एकस्मान्न पञ्चाशमासते एकस्मान्न पञ्चाशमित्येकस्मात् न पञ्चाशम् आसते विराजमेव विराजमिति विराजम् एव गच्छन्त्यन्नादाः
अन्नादा भवन्ति अन्नादा इत्यन्न अदाः भवन्त्यतिरात्रौ अतिरात्रावभितः अतिरात्राविद्यति रात्रौ अभितो भवतः भवतोऽन्नाद्यस्य अन्नाद्यस्य परिगृहेद्यै अन्नाद्यस्येद्यन्न अद्यस्य परिगृहेद्या इति परिगृहेद्यै संवत्सराय दीक्षिष्यमाणाः संवत्सरायेति संवत्सराय दीक्षिष्यमाणाः एकाष्टकायां दीक्षेरन् एकाष्टकायामित्येक अष्टकायां दीक्षेरन्नेषा एषा वै संवत्सरस्य पत्नी संवत्सरस्येति संवत्सरस्य पत्नी यदेकाष्टका एकाष्टकैतस्याम् एकाष्टकेद्येक अष्टका एतस्याम् वै वा एषः एष एतागुं रात्रिं वसति साक्षादेव साक्षादिति स अक्षात् एव संवत्सरमारभ्य संवत्सरमिति संवत्सरम् आरभ्य दीक्षन्ते आरभ्येद्यारभ्य दीक्षन्तार्तं वै वा एते संवत्सरस्येति संवत्सरस्य अभिदीक्षन्ते दीक्षन्ते ये एकाष्टकायां दीक्षन्ते एकाष्टकायामित्येक अष्टकायां दीक्षन्तेऽन्तनामानौ अन्तनामानावृतो अन्तनामाना विद्यन्तनामानौ ऋतो भवतः ऋतो इत्यृतो भवतो व्यस्तं वै व्यस्तमिति व्यस्तं वा एते संवत्सरस्येति संवत्सरस्य अभिदीक्षन्ते दीक्षन्ते ये एकाष्टकायां दीक्षन्ते एकाष्टकायामित्येक अष्टकायां दीक्षन्तेऽन्तनामानौ अन्तनामानावृतो अन्तनामाना विद्यन्तनामानौ ऋतो भवतः ऋतो यद्यृतो भवतः फाल्गुनी पूर्णमासे दीक्षेरन् फाल्गुनी पूर्णमास इति फाल्गुनी पूर्णमासे दीक्षेरन्मुखं वै वा एतत् संवत्सरस्य यत् संवत्सरस्येति संवत्सरस्य यत् फाल्गुनी पूर्णमासः फाल्गुनी पूर्णमासो मुखतः फाल्गुनी पूर्णमास इति फाल्गुनी पूर्णमासः मुखतः एव संवत्सरमारभ्य संवत्सरमिति संवत्सरम् आरभ्य दीक्षन्ते आरभ्येद्यारभ्य दीक्षन्ते तस्य
तस्यैका एकैव एव निर्यायते निर्येति निहीया साम्येघ्ये विशोवान् साम्येघ्य इति साम्येघ्ये विशोवान् सम्पद्यते विशोवान् इति विशोवान् सम्पद्यते चित्रापूर्णमासे सम्पद्यत इति सम्पद्यते चित्रापूर्णमासे दीक्षेरन् चित्रापूर्णमास इति चित्रापूर्णमासे दीक्षेरन्मुखम् मुखं वै वा एतत् संवत्सरस्य यत् संवत्सरस्येति संवत्सरस्य यच्चित्रापूर्णमासः चित्रापूर्णमासो मुखतः चित्रापूर्णमास इति चित्रापूर्णमासः मुखत एव संवत्सरमारभ्य संवत्सरमिति संवत्सरम् आरभ्य दीक्षन्ते आरभ्येद्यारभ्य दीक्षन्ते तस्य न काचन निर्या भवति निर्येति निहीया भवति चतुरहे पुरस्तात् चतुरः इति चतुः अहे पुरस्तात् पौर्णमास्यै दीक्षेरन् पौर्णमास्या इति पौर्णमास्यै दीक्षेरन् तेषामेकाष्टकायाम् क्रयः एकाष्टकायामित्येक अष्टकायाम् क्रयः सम्पद्यते तेनैकाष्टकाम् एकाष्टकामित्येक अष्टकाम् न छम्बट् कुर्वन्ति तेषाम् पूर्वपक्षे सुत्या पूर्वपक्ष इति पूर्वपक्षे सुत्या सम्पद्यते पूर्वपक्षम् मासाः पूर्वपक्षमिति पूर्वपक्षम् मासा सम्पद्यन्ते ते पूर्वपक्ष उत पूर्वपक्ष इति पूर्वपक्षे उत्तिष्ठन्ति तान् उत्तिष्ठत ओषधयः उत्तिष्ठत यद्यते तिष्ठतः ओषधयो वनस्पतयो न अनोद उत्तिष्ठन्ति तान् कल्याणी कीर्तिरन अनोद उत्तिष्ठन्त्यरात्सुरिमे इमे यजमाना इति तदनु सर्वे राध्रुवन्ति सुवर्गम् वै सुवर्गमिति सुवर्गम् वा एते लोकयन्ति ये सत्रमुपयन्ति उपयन्ति अभीन्धते इन्धत एव
दीक्षाभिः दीक्षाभिरात्मानम् आत्मानग्रश्रपयन्ते श्रपयन्त उपसद्भिः उपसद्भिर्द्वाभ्याम् उपसद्भिरित्युपसद्भिः द्वाभ्याम् लोमाव अवद्यन्ति यन्ति द्वाभ्याम् त्वचम् द्वाभ्यामसृत् द्वाभ्याम् मागुंसम् द्वाभ्यामस्थि द्वाभ्याम् मज्जानमात्मदक्षिणम् वै आत्मदक्षिणमित्यात्मदक्षिणम् वै आत्मानमेव दक्षिणान्येत्वा सुवर्गम् लोकमिति सुवहागम् लोकयन्ति शिखामनो प्रवपन्ते अथो रघीयागम् सः रघीयागम् सः सुवर्गमिति सुवहागम् अयामेति इति ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः अतिरात्रः परमः अतिरात्र यद्यतिरात्रः परमो यज्ञक्रतूनाम् कस्मात् यज्ञक्रतूनामिति यज्ञक्रतूनाम् कस्मात् तम् प्रथमम् उपयन्ति एतद्वै वा अग्निष्टोमम् प्रथमम् अग्निष्टोममित्यग्ने सोमम् प्रथममुपयन्ति यन्त्यथ उक्थ्यमथ षोडशिनमथ अतिरात्रमनुपूर्वम् अतिरात्रमिद्यते रात्रम् अणपूर्वमित्यनपूर्वम् यज्ञक्रतोनुपेद्य यज्ञक्रतोनिति यज्ञक्रतोन् उपेद्येद्युपायुज्य तानालभ्य परिगृह्य सोमम् परिगृह्येति परिगृह्य सोममेव एतत्पिबन्तः आसते ज्योतिष्टोमम् प्रथमम् ज्योतिष्टोममिति ज्योतिः स्तोमम् प्रथममुपयन्ति यन्ति ज्योतिष्टोमो वै ज्योतिष्टोम इति ज्योतिः स्तोमः वै स्तोमानाम् मुखम् मुखत एव स्तोमान् प्रयुञ्जते ते सर्गस्तुता विराजम् सर्गस्तुता संस्तुताः विराजमिति विराजम्
सम्पद्यन्ते पद्यन्ते द्वे द्वे च द्वे इति द्वे चर्चौ ऋचावति अतिरिच्येते ऋच्येते एकया ऋष्येते इति ऋच्येते एकया गौः गौरतिरिक्तः अतिरिक्त एकया अतिरिक्त इत्यतिरिक्तः एकयायुः आयुरोणः ओणः सुवर्गः सुवर्गो वै सुवर्ग इति सुवहगः वै लोकः लोको ज्योतिः ज्योतिरोर्विराट् विराट् सुवर्गम् विराडिति विराट् सुवर्गमेव सुवर्गमिति सुवहगम् एव तेन लोकम् लोकयन्ति यन्ति रथन्तरम् दिवा रथन्तरमिति रथन्तरम् दिवा भवति रथन्तरम् नक्तम् रथन्तरमिति रथन्तरम् नक्तमिति इत्याहुः आहुर्ब्रह्मवादिनः ब्रह्मवादिनः केन ब्रह्मवादिन इति ब्रह्मवादिनः केन तदजामि अजामीति इति सौभरम् तृतीयसवणे ब्रह्मसामम् तृतीयसवण इति तृतीयसवणे ब्रह्मसामम् बृहत् ब्रह्मसाममिति ब्रह्मसामम् बृहत् तन्मध्यतः मध्यतो दधति विधत्यै तेन विधत्यादिति विधत्यै तेनाजामि त्यजामि श्रद्धयाग्निः समिध्यते श्रद्धया विन्दते हविः श्रद्धाम् भगस्य मूर्धनि वचसा वेदयामसि प्रियज्ञश्रद्धे ददतः प्रियज्ञश्रद्धेदिदासतः प्रियम् भोजेषु यज्वस इदम् उदितम् ग्रधि यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवम् भोजेषु यज्वस अस्माकमुदितम् ग्रधि श्रद्धाम् देवा यजमानाः वायुगोपा उपासते श्रद्धागम् हृदयया गोत्या श्रद्धया हूयते हविः श्रद्धाम् प्रातर्हवामहे श्रद्धाम् मध्यम् दिनम् परि श्रद्धागम् सूर्यस्य निमृति श्रद्धे श्रद्धापये हमा श्रद्धा देवानधिवस्ते श्रद्धा विश्वमिदम् जगत् श्रद्धाम् कामस्य मातरम् हविषा वर्धयामसि कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथ